अथाष्टषष्टितमः सर्गः। अथाहमुत्तरम् देव्या पुनरुक्तः स सम्भ्रमम्। तव स्नेहान्नरव्याघ्रसौहार्दादनुमान्य च एवम् बहुविधम् वाच्यो रामो दाशरथिस्त्वया। यथा माम् प्राप्नुयाच्छीघ्रम् हत्वा रावणमाहवे, यदि वा मन्यसे वीरवसैकाहमरिन्दम। कस्मिंश्चित् संवृते देशे विश्रान्तश्वो गमिष्यसि, मम चाप्यल्पभाग्यायाः सान्निध्यात् तव वानर। अस्य शोकविपाकस्य मुहूर्तम् स्याद्विमोक्षणम्। गते हि त्वयि विक्रान्ते पुनरागमनाय वै, प्राणानामपि सन्देहो मम स्यान्नात्र संशयः। तवादर्शनजः शोको भूयो माम् परितापयेत्। दुःखात् दुःखपराभूताम् दुर्गताम् दुःखभागिनीम् अयम् च वीरसन्देहस्तिष्ठतीव ममाग्रतः। सुमहांस्त्वत्सहायेषु हर्यृक्षेषु हरीश्वर, कथम् नु खलु दुष्पारम् तरिष्यन्ति महोदधिम्। तानि हर्यृक्षसैन्यानि तौ वा नरवरात्मजौ, त्रयाणामेव भूतानाम् सागरस्यास्य लङ्घने। शक्तिस्याद्वैनते यस्य वायोर्वातवचानघा, तदस्मिन् कार्यनिर्योगे वीरैवम् दुरतिक्रमे। किम् पश्यसि समाधानम् ब्रूहि कार्यविदाम्बर, काममस्य त्वमेवैकः कार्यस्य परिसाधने। पर्याप्तः परवीरघ्रयशस्यस्ते बलोदयः, बलैः समग्रैर्यदि माम् हत्वा रावणमाहवे, विजयी स्वपुरीम् रामो नयेत्तत्स्याद्यशस्करम्। यथाहम् तस्य वीरस्य वनादुपधिनाहृता, रक्षसा तद्भयादेव तथा नार्हति राघवः। बलैस्तु सङ्कुलाम् कृत्वा लङ्काम् परबलार्दनः, माम् नयेद्यदि काकुत्स्थस्तत्तस्य सदृशम् भवेत्। तद्यथा तस्य विक्रान्तमनुरूपम् महात्मनः, भवत्याहवशूरस्य तथा त्वमुपपादय। तदर्थोपहितम् वाक्यम् प्रश्रितम् हेतुसंहितम्। निशम्याहम् ततः शेषम् वाक्यमुत्तरमब्रुवम्। देवि हर्यर्क्षसैन्यानामीश्वरः प्लवताम्बरः, सुग्रीवः सत्त्वसम्पन्नस्त्वदर्थे कृतनिश्चयः। तस्य विक्रमसम्पन्नाः सत्त्ववन्तो महाबलाः, मनः सङ्कल्पसदृशा निदेशे हरयस्थिताः। येषान्नोपरिनाधस्तान्न तिर्यक्सज्जते गतिः, न च कर्मसु सीदन्ति महत्स्वमित तेजसः। असकृतैर्महाभागैर्वानरैर्बलसंयुतैः, प्रदक्षिणीकृता भूमिर्वायुमार्गानुसारिभिः। मद्विशिष्टाश्च तुल्याश्च सन्ति तत्र वनौकसः, मत्तः प्रत्यवरः कश्चिन्नास्ति सुग्रीवसन्निधौ। अहम् तावदिह प्राप्तः किम् पुनस्ते महाबलाः, न हि प्रकृष्टाः प्रेष्यन्ते, प्रेष्यन्ते हीतरे जनाः। तदलम् परितापेन देवि मन्युरपैतु ते, एकोत्पातेन ते लङ्कामेष्यन्ति हरियूथपाः। मम पृष्ठगतौ तौ च चन्द्रसूर्या विबोधितौ, त्वत्सकाशम् महाभागे नृसिंहावागमिष्यतः। अरिघ्रम् सिंहसङ्काशम् क्षिप्रम् द्रक्ष्यसि राघवम्। लक्ष्मणम् च धनुष्मन्तम् लङ्काद्वारमुपागतम्, नखदंष्ट्रायुधान् वीरान् सिंहशार्दूलविक्रमान्, वानरान् वारणेन्द्राभान् क्षिप्रम् द्रक्ष्यसि सङ्गतान्। शैलाम्बुदनिकाशानाम् लङ्कामलयसानुषु, नर्दतान् कपिमुख्यानाम् न चिराच्छ्रोष्यसे स्वनम्। निवृत्तवनवासम् च त्वया सार्धमरिन्दमम्, अभिषिक्तमयोध्यायाम् क्षिप्रम् द्रक्ष्यसि राघवम्। ततो मया वाग्भिरदीनभाषिणा शिवाभिरिष्टाभिरभिप्रसादिता, उवाह शान्तिम् मम मैथिलात्मजातवातिशोकेन तथापि पीडिता। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये
सुंदरकांडे अष्टषष्टितमः सर्गः सुंदरकांडं संपूर्णम्।